ॐ नमो नारायणाय। सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि भालान्तरं कारुण्याकुलनेत्रमाद्रहसितोल्लासं सुनासापुटम्। गण्डोद्यन्मकराभकुण्डलयुकं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे। केयूराङ्गतकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्घारिपङ्केरुहाम्। काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम्। यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि। सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो। तत्तादृङ्मधुरात्मकं तव वपु सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि। तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्जक प्रेमस्थैर्यमयाद चापलबला चापल्यवार्तोदभूत्। लक्ष्मीस्तावकरामणीयकहृदैवेयं परेष्वस्थिरेति अस्मिन्नन्यदपि प्रमाणमधुरा वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जना तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा। एवं भूतमनोज्ञतानवसुधा निष्यन्तसन्तोहनं त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम्। सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासञ्जित्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः। एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयादृशोत्तमतरो योगीश्वरैर्गीयते। सौन्दर्ये करसात्मके त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा। निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधं त्वद्दूरेत्य फलं यदौपनिषद ज्ञानोपलभ्यं पुनः। त्वत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी। अत्यायासकराणि कर्मपटलानाचर्य निर्यन्मला बोधे भक्तिपधेऽथवाप्युचितताम् आयान्ति किं तावता। क्लिष्ट्वा तर्कपधे परं तव वपुर्ब्रह्माख्यमन्यै पुनः चित्तैर्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरे। त्वद्भक्तिस्तु कधारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्त्वन्नति। सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पद प्रेमप्रौढिरसाद्रता द्रुततरं। वातालयाधीश्वर।